अपार करुणा सिंधु ज्ञानगम ज्ञानरूपिणं श्री चंद्रशेखर गुरु प्रणतोस्मि सदा मुदा अतिवंत विराजमानान् विदुषप्रणम्य किंचिदिव कुसुमाञ्जलौ इदानीन्तन समाप्तकारिकाम् अवलम्ब्य किंचिदुच्यते अन्यथा परिपूर्णता न स्यादिति मम सुहृद्वर्येण देवदानमहोदयेन उक्तमस्ति। आवयोः सहयोगित्वमस्ति काञ्ज्यं ततः परं सौहृदं वेदमानं वर्तते। तत्र कारिका केवला उच्यते कार्यायोजनहृत्यादेः पदात् प्रत्येकश्रुतेः वाक्या संख्याविशेषाच्च साध्यो विश्वविदर्मीयः चतुर्थस्तपकपर्यन्तम् ईश्वरः न सिद्धः किं प्रमाणम् ईश्वरस्येति विचारे आचार्याः नवहेतून् प्रतिपादयन्ति। तत्र कार्यात् इति वर्तते। तत्र कार्यत्वमिति वक्तव्यमस्ति। यतोहि मुक्तावल्यादौ क्षित्यं गुरादिकं कर्तव्यं कार्यत्वादित्यस्ति। अतः मया एवं उच्यते कार्यादित्यस्य तात्पर्यादित्येव वरमिति मम चिन्तनमस्ति। अथवा कार्यत्वात् इति भवतां कृते अयं प्रश्नः मया वक्तुं शक्यते, चिन्ता नास्ति। तात्पर्यादित्येव किन्तु ग्रन्थे उभयसारिव्याख्यां दृश्यते। अनन्तरं कृत्युद्देश्यं कार्यं भावप्रधानोद्देशः उद्देश्यत्वम् अतः उद्देशः। तत्र अन्यदपि तत्र वाक्यमस्ति स्वच्छ मृदुप्रहृदयः तत्र भावनिर्देशः इत्यस्ति। कार्यपक्षकम् अनुमानम् इति अध्यक्षेण भाषणे विचारे समयः नास्ति। वस्तुतः सर्वेपि विचारप्रियाः, परन्तु चतुर्वादनाभ्यन्तरे समाप्रियः। कार्य आयोजन धृत्यादेः धृत्यादिः पक्षः तथा कार्यपक्षकं तथा नास्ति भोः। कार्यादित्यादेः इत्यस्ति तथा नास्ति भोः। कार्यायोजन धृत्यादेः पदात् प्राचीनैः कार्यात् इत्येव लिख्यते प्राचीनग्रन्थेषु। प्राचीनग्रन्थेषु कार्यहेतुक अनुमानम् इत्येव लेखनं दृश्यते। कार्यहेतुक अनुमानं चेत् प्रयोगः कथं वर्तते? कार्यत्वादित्येव प्रयोगः। कार्यहेतुकम् अनुमानं चेत् कार्यं हेतुः भवति। कार्यत्वं हेतुः परन्तु लेखनं कार्यहेतुकम् अनुमानं। मृदुत्वं नाम तथा मृदुत्वमिति तथा स्वच्छमृदुप्रभेत्यस्ति तत् वक्तुं शक्यते। एवरूपेण नवभिः लिङ्गैः विश्ववित् सर्वज्ञः अव्ययः नित्यः ईश्वरः साध्यः इति ईश्वरः इदानीं सिद्धः इति अहं विनोमि। मम इदानीं वक्तव्यमस्ति। तस्य श्लोकभागः अस्ति पुष्पमालानुषङ्गेन सूत्रं शिरसि धार्यते इति। अत्र लोकोऽपि सूत्रं शिरसि धत्ते। इदानीम् अस्य सभायां पुष्पाणि बहूनि सन्ति, विद्वत् रूपाणि। यदि शिखा न दृढा भवति तर्हि सूत्रे रबर् बेण्ड् भवति। सूत्ररूपेण मलयाळभाषायामपि सूत्ररूपेण वाक्यमस्ति। तद्वत् अहम् आदिष्टः वस्तुतः न्यायशास्त्राध्ययनं
अध्ययने भवतां न्यायशास्त्र अध्ययनम् अहं वदामि, अहं जानामि। तेषां न्यायशास्त्रे महती रुचिः आसीत्। एतेषां न्यायशास्त्रगुरवः यसक् शास्त्रिणः। तदपेक्षया महाविद्यालय इति नाम दत्तं कर्माचार्यैः। भवद्भिः शब्दशक्ति प्रकाशे अधीतः किल यसक् शास्त्रिणः सन्ति। इदानीमपि सम्पूर्णं कारिका स्मरामि। पश्यन्तु। दिनद्वयव्यापिनी इयं सभा सम्यक् सम्पन्ना। अत्र विचारविषयाः बहवः उपस्थापिताः, परन्तु विचारः पूर्णः इति न वक्तुं शक्यते। एतादृशस्थितौ अपि अस्याः सभायाः प्रयोजनं महदस्ति इति अहं चिन्तयामि। यद्यपि विचारः पूर्णः इति नास्ति कुत्रापि, एकोपि विषयः समग्रतया न शक्यः प्रतिपादयितुं न शक्यः तावान् कालः नास्ति, तथापि रुचिम् उत्पादयितुम् अयमपि एकः ग्रन्थः अस्ति, पठनीयः अध्येतव्यः ग्रन्थः इति ज्ञापयितुं तु एतादृशसभायाः आयोजनम् अत्यन्तम् उपकरोति इति अहं चिन्तयामि। मयापि कश्चन वाक्यार्थः दृष्टः, परन्तु वक्तुम् अवकाशो नास्ति। एकं वाक्यं वदामि। तत्र तृतीयस्तबके ईश्वरबाधकत्वेन प्रमाणानां निरूपणावसरे मीमांसकसम्मतम् उपमानं दूषितं, समीचीनं दूषितं। दूषणावसरे एकम् इदम् उक्तं, साधर्म्यमिव वैधर्म्यमपि मानवेवं प्रसज्यते इति। साधर्म्यम् एकम् उपमानं, साधर्म्यदर्शनेन एकम् उपमानं, वैधर्म्यदर्शनेनापि उपमानं स्यात् तव मते इति। न्यायमते इदम् अनिष्टमिति न। न्यायमते तु सादृश्यविशिष्टपिण्डदर्शनात् शक्तिग्रहः एव खलु, पदस्य शक्तिग्रहः एव खलु उपमानस्य फलं। तत् सादृश्यविशिष्टपिण्डदर्शनात् यथा भवति तथा वैधर्म्यविशिष्टपिण्डदर्शनादपि भवति। अतः अनिष्टं नास्ति, परन्तु मीमांसकानां तु इदम् अनिष्टं। यथा तेषाम् उपमानस्य कुत्र उपयोगः इत्युक्ते अतिदेशे उपयोगः अस्ति, तत्र उपयोगः, तत्र वैधर्म्यं नास्ति, उपयोगो नास्ति। एवञ्च साधर्म्यमिव वैधर्म्यमपि मानवेवं तस्य उपयोगः नास्ति खलु। तथा न, अप्रकृतया बहवः भवन्ति। विशिष्य इयमेव प्रकृतिः इति निर्णये उपयोगः उपमानस्य अपेक्षते, तत्र उपयोगः नास्ति वैधर्म्यस्य। किञ्च तत्र उपविनोमि इति अनुव्यवसायः अपि मीमांसकदृष्ट्या कर्तुं न शक्यते। यत्र वैधर्म्येन किञ्चित् ज्ञायते तत्र। अस्तु, अयम् एकः विषयः तत्र बुद्धिस्थः वर्तते। पूर्वम् एकवारम् उक्तः अयं विषयः, अहं न स्मरामि। मम का स्थितिः इत्युक्ते, बहोः कालात् प्राक् यत् पठितं तत् स्मर्यते, परन्तु मध्ये यत् सम्पदं सर्वं तिरुपति विद्यापीठे भवद्भिः कदाचित् 15 वत्सरेभ्यः प्राक् मन्ये कदाचित्। अस्तु, एतावदेव कुसुमाञ्जलिग्रन्थे कश्चन विषयः मयापि वक्तव्यः इति अस्तु, मम महान् सन्तोषः। कार्यक्रमेण अस्माकं तु अतीव उपयोगः अस्ति इति उक्त्वा विरमामि। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्।
अज्ञानां जाह्नवीतीर्थं विद्यातीर्थं विवेकिनां सर्वेषां सुखदं तीर्थं भारतीतीर्थमाश्रये विद्याविनयसम्पन्नं वीतरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विधुशेखरभारतीम्। अत्र सभायां विराजमानान् विद्वत्तल्लजान् संवन्द्य सभायाम् अस्यां मया किञ्चिदिव अवश्यं वचनं वक्तव्यमिति धिया उपस्थाप्यते। अत्र प्राचीनन्यायशास्त्रार्थ विचारसंगोष्ठी दिनद्वयव्यापिनी इदानीं सुसम्पन्ना वर्तते। अस्याञ्च बहवः विद्वांसः स्वीयान् वाक्यार्थान् उपस्थापयामासुः उपास्थापयन् मया सर्वे वाक्यार्थाः श्रुताः। अत्र न्यायकुसुमाञ्जलिग्रन्थे वाक्यार्थविचारः प्रायशः बहुत्र न दृश्यते। क्वचिदेव सभासु अस्य ग्रन्थस्य कदाचिदेव वाक्यार्थविचारः भविष्यति। प्रायशः विद्यालयेषु अस्य ग्रन्थस्य अध्ययनं प्रायः नास्ति इति भाति। क्वचित् इदानीम् अस्य ग्रन्थस्य अध्ययनं परिदृश्यमानमस्ति। प्राचीनपठ्यग्रन्थेषु प्राचीनकाले पठ्यग्रन्थेषु अयमपि ग्रन्थः अन्यतमः आसीत् इति विभावये। श्रीचरणाः जगद्गुरवः नवीनन्यायशास्त्रपाठानन्तरम् इममपि ग्रन्थम् अवश्यं पाठयन्ति। मामपि अपाठयन्, परन्तु 20 वर्षेभ्यः पूर्वं मया अस्य ग्रन्थस्य अध्ययनं कृतं। तथापि पुनः श्रवणेन ते विषयाः इदानीं स्मृताः सन्ति। यद्यपि अत्र वर्तमानाः विद्वांसः सर्वे नवीनन्याये परिणताः सन्ति, एतैः शास्त्रिभिः उक्तरीत्या प्राचीनग्रन्थमपि स्वयम् अथवा गुरुमुखाद्वा अधिगम्य अत्र सम्यक्तया स्वीयं विषयम् उपास्थापयन् प्रायशः तत्रैव ग्रन्थकारैः उक्तरीत्या जन्मसंस्कारविद्यादेहे शक्ते स्वाध्यायकर्मणोः ह्रासदर्शनतो ह्रासः सम्प्रदायस्य मीयताम्। प्राचीनकाले सर्वेपि षडङ्गसहित वेदाध्ययनं कुर्वन्ति स्म। ततोपि पूर्वतनकाले सहस्रशाखः वेदः अध्यगायि, अनन्तरं वेदः विभक्तान् वेदान् अधीयते स्म। अनन्तरकाले गते सति षडङ्गः एकः, इदानीम् एका शाखा अधीयते। तत्रापि इदानीं सर्वेपि एकां शाखां नाधीयते, तादृशी स्थितिरस्ति। अतः काले अस्मिन् काले अध्ययनशक्तिः ह्रासङ्गता वर्तते। एवं जन्मादिषु विषयेपि शक्तेः ह्रासः परिदृश्यते। अथापि इदानीन्तनकाले एतादृशविद्वांसः शास्त्राणि अधीत्य सभायां सम्यक्तया उपपादयन्तः तरुणविद्वांसः दृश्यन्ते इति भगवतः परमेश्वरस्य करुणाविशेष एव इति विभावये। अतः एतादृशां सभायां विदुषः द्रष्टुं वयं शक्नुमः। एतादृशीं सभां प्रति त्वया गन्तव्यमिति तदा तदा श्रीचरणाः समादिशन्ति। यदि अवकाशः लभ्यते ईदृशीषु सभासु मम उपस्थितिः भवितुमर्हति। यतः सर्वे विद्वांसः शृङ्गगिरिं प्रति नागमिष्यन्ति, केचन एव आगमिष्यन्ति। सर्वेषां परिचयः अथवा तेषां विद्वत्ता अस्माभिः साक्षात् कर्तुं न शक्यते।
अतः बहिः गम्यते चेदेव एतादृशीषु सभासु एतादृशः विदुषः वयं ज्ञातुं शक्नुमः पाण्डित्यं कीदृशं भवति तस्य विदुषः परिश्रमः कियान् वर्तते इति स्पष्टतया अवगन्तुं शक्यते। अस्माभिरपि विद्यार्थिनः कथं सज्जीकरणीयाः विद्यार्थिनः तद्विद्यार्थिनः इति बहवः सज्जीकृताः तथा इतोपि प्रशिष्याः सन्ति तथा न तथापि ईदृश्यां सभायाम् अस्माभिः भागः गृह्यते चेत् परिसरविशेषः अवगम्यते। अन्येषां विदुषां परिश्रमविशेषः कीदृशः इति अस्ति इत्यप्यवगम्यते। अतः अस्यां सभायां भागं गृहीत्वा अहं मां धन्यं मन्ये सर्वान् विदुषः सम्बन्ध्य। एवमेव न्यायकुसुमाञ्जलेः प्रसारः सर्वत्र भवतु, अध्यापनपद्धतिः सर्वत्र प्रसृता भवतु इति आशासानः मदीयानि वचांसि द्वित्राणि समाप्यन्ते। नमः सदसस्पतये। वक्तव्यमेव इति नियमः। एतदर्थम् अन्ते न वदामि इति तावान् विधेयतां प्रदर्शयामि। आचार्यः कुतः उदयनः इति तु स्पष्टं। साक्षात्कारः जातः अस्यां सभायां। केवलम् आचार्यकृतकारिकायाः पारायणेन तथा तेनैव कृतस्य व्याख्याविशेषस्य अध्ययनेन च एतावती शक्तिः अस्मिन् ग्रन्थे अस्ति इति न अस्माभिः ज्ञातुं शक्यते। यथा अत्र सभायां विशेषज्ञानम् अभूत्। पठितं मया सकृत्। अयं ग्रन्थः आन्तं यथा श्रीमद्भागवतं तद्वत् पारायणं कृतं कर्तव्यमिति भावेन। परन्तु अत्र विद्वांसः तस्य एकैकस्य विषयस्य आन्तं गत्वा तत्र विद्यमानानां विषयाणां कोटिक्रमेण यदा निरूपणम् अकार्षुः तेन वयमपि इतोपि किञ्चित् ज्ञानाधिक्यं प्राप्तवन्तः इति प्रप्रथमं सर्वान् प्रणमामि। तत्रापि विशिष्य अध्यक्षान् सर्वेपि विद्वांसः यदा एवम् अनुवादः भवति तत्र समग्रस्य ग्रन्थस्य प्रतिनिधिः कश्चन अपेक्षितः। तत्र नासा रज्जुं स्वीकृत्य एतावदेव वक्तव्यम् इति नासारज्जु स्वीकर्ता कश्चन अपेक्षितः। क्वचित् किं भवति सर्वेपि विद्वांसः तेषां नासारज्जुः कस्य हस्ते भवेत् इति क्लेशः भवति। अतः इमं विषयं वदतु इमं विषयं वदतु तथा अत्र एषः विषयः योऽयं कुसुमाञ्जलिग्रन्थः कदाचित् तेन सम्पादनमपि कृतम्। अपि च कारिका अपि शिरसि अस्ति। यदा एतद् भवति तदा वक्तुरपि धैर्यं भवति। यदि मया विस्मर्यते तर्हि कश्चन तत्र उत्थाप्य ददाति इति। सः पुरतः भवेत्। तत्तु महदामोदस्थानमस्ति। कञ्चन विषयं किम् अनुवदामि? मास्तु खलु? अस्तु। तर्हि आदौ सत्पक्षप्रसरः। इदानीं सत्पक्षप्रसरो जातः। अयं सतां पक्षः। न केवलं कुसुमाञ्जलिः सत्पक्षप्रसरः, अयं न्यायः अपि सत्पक्षप्रसरः। तत्र श्लोकपठनमात्रेण कोऽपि विषयः विशिष्य न ज्ञायते। परन्तु कुसुमाञ्जलिः तथा न्यायः उभयस्यापि विशेषणत्वेन तद्दत्वा अयं ग्रन्थकारः स्वयं कविः इति विज्ञायते। समग्रस्य विषयस्य एकस्मिन् श्लोके सङ्ग्रहः। प्रप्रथमं प्रथमस्तबकस्य प्रतिपाद्यः विषयः कः, सः समग्रः श्लोके सङ्गृह्यते। ततः परं कारिकासु विस्तारः।
सकृतस्य ग्रन्थस्य स्वयमेव व्याख्याता एषा परंपरा बहुशः एतस्मात् आरब्धा विश्वनाथतर्कपञ्चाननः तदनन्तरं मन्दभट्टादिः एवं सकृतस्य ग्रन्थस्य स्वयमेव व्याख्यां कुर्वन्ति इति एषा परंपरा अत्र आरब्धा। एतेन तु न्यायशास्त्रे महती शक्तिरस्ति इति स्पष्टं ज्ञायते। ततस्तु अन्ते वदति एतस्य ग्रन्थस्य अध्ययनं सर्वेपि कुर्युः अथापि आस्तिकाः भवन्ति इति नास्ति निश्चयः। कुसुमाञ्जलिं स्वीकृत्य भगवतः पदयुगे संस्थापयामि तेन वामदक्षिणकरयोः वासितत्वं भवति भवतु मा वा तेन भवतु वा मा वा परन्तु भगवतः पादयोः निक्षेपेण मम पुण्यविशेषप्राप्तिर्भवति इति परम आस्तिकः वर्तते। एतस्य आस्तिक्येन सर्वे आस्तिकाः नास्तिकाश्च उपकृताः मत्सदृशाः। एतद् ग्रन्थस्य अयमपि अस्ति विशेषः अस्य ग्रन्थस्य प्राचीनन्यायग्रन्थः एषः। ततः परं ये वेदान्तिनः तेपि इमम् अधीत्य इदं ग्रन्थम् अधीत्य तस्य विषयान् तेन तस्य वाक्यानुसारेणैव निरूप्य तस्य निरसने वा तस्य स्वीकारे वा प्रवर्तन्ते इति सर्वेषाम् उपजीव्य ग्रन्थकर्ता अयमस्ति इति सर्वोपजीव्यः अस्ति। तादृशाय उदयन प्रकाशित भगवदुदयाय च प्रणम्य मदीयाद् वाग्व्यापारात् विरमामि। नमस्काराः। नमस्सभाये विद्वद्वरेभ्यः मम सादरं प्रणामाः। समीचीनमस्ति। विद्वद्वरेभ्यः तत्र अस्माकं राजन् महोदयेभ्यः आचार्येभ्यः मणिशास्त्रिभ्यः तथा तत्र व्याकरणादिशास्त्रेषु नितान्तं परिश्रान्तेभ्यः अस्माकं नागराजभट्टेभ्यः विदितवेदितव्येभ्यः अस्माकं सत्यनारायणाचार्येभ्यः पुरतः विद्यमानः अस्माकं सर्वेषामपि परमपूज्यस्थानानि परमपूज्यस्थानं ते भवन्ति अस्माकं शास्त्रिपादाः। सर्वेभ्यः मम प्रणामाः। दिनद्वयम् इयं तत्र गोष्ठी सम्पन्ना। महान् आनन्दः अत्र वर्तते। कुसुमाञ्जलिग्रन्थस्य विषये मया प्रातः कश्चन विषयः उक्तः। अस्मात् महाविद्यालयात् आरम्भो जातः द्रविडदेशे इति। तत्र अवशिष्टं किञ्चित् वदामि। तत्र वाक्यार्थकरणे एव निर्बन्धः अस्ति एतावति काले समापनीयम् इति। तत्र एतादृश विषये निर्बन्धः नास्ति। तत्र इदं मया श्रुतम् अस्माकं गुरूणां मुखात्। अस्माकं गुरवः मधुरान्तकं वीरराघवाचार्याः, तेषां गुरवः स्वच्छनं श्रीनिवासाचार्याः इति आसन्। न तेषां सतीर्थ्याः एते वीरराघवाचार्याः। तेषां सर्वेषां गुरवः स्वच्छन्नं श्रीनिवासाचार्याः इति। ते मैसूरुनगरे कस्तूरिरङ्गाचार्याः इति आसन्। ते क्रोडपत्रादि निर्मातारः। बाल्ये वयसि एव दिवङ्गतः। तेषां सकाशे अधीत्य आगतः। तस्मिन् काले एवम् आसीत् प्रथा, मैसूरुतर्कः इति उच्यते। मैसूरुनगरे गत्वा तर्कशास्त्रम् अधीत्य आगम्यते चेत् सा विद्वान् इति मन्यते। अत एव एते सर्वे मैसूरुनगरे अधीयते। मैसूरुनगरे अध्ययनं प्रसिद्धमासीत् तर्कशास्त्रस्य। तत् स्वच्छनं श्रीनिवासाचार्याः राजास् कालेज् इति इदानीमपि अस्ति इति मन्ये, मया न दृष्टं। तिरुवयारु इति प्रसिद्धक्षेत्रे अद्भुत पञ्चनदक्षेत्रं तत्र कालेज् इदानीम् अस्ति, परन्तु नाम्ना वर्तते। तदानीं तावत् महान्तः विद्वांसः ततः उत्पन्नः। तत्र वेपतूरु सुब्रह्मण्यशास्त्री महाभागः, शाब्दतरङ्गिण्यादि निर्माताः, अद्भुत लेखन शैलीवन्तः ते। एते सर्वेपि सहपाठिनः, सतीर्थ्याः सहपाठिनश्च। तस्मिन् समये एव कुपुसां शास्त्री महाभागैः उक्तमस्ति, न्यायकुसुमाञ्जलिग्रन्थः महान् ग्रन्थः अस्ति, सर्वैः अपि पठनीयम् इति। तदानीमपि मद्रास् संस्कृतविश्वविद्यालये
न्यायविभागः नासीत्। अतः कुत्र न्यायविभागः अस्ति इति ज्ञात्वा तत्र आदेशः प्रदर्शितः प्रेषितः। राजास् कालेज् मध्ये आसीत्, तत्र आदेशः प्राप्तः। तदानीं प्रांशुपालैरुक्तं न्यायकुसुमाञ्जलिः पाठनीयः इति। एते स्वच्छनं श्रीनिवासाचार्यः महान्तः तार्किकः, नवीनतर्के, यतः एतेषां गुरवः साधारणास्तु न भवेयुः। तैरुक्तम् अहं पाठयामि इत्युक्तं। तैः पुस्तकं दृष्ट्वा न पाठ्यते स्म तथा तेषां न्यायग्रन्थेषु दार्ढ्यम् आसीत्, तथा दार्ढ्यम् आसीत्। अस्माकं तर्कसङ्ग्रहोऽपि न गच्छति पुस्तकं विना। तदानीं किम् आसीत्, अयं ग्रन्थः पठितः छात्रेण, भवान् पठतु अहं वदामि इति। सत्पक्षप्रसरसतां परिमळ प्रोद्बोधबद्धोत्सवः विम्लानोन इमर्दनेन मृतरसप्रस्यन्द माध्वीकभूः इत्युक्तम्। अस्य श्लोकस्य अर्थवर्णनं तैः कर्तुं न शक्यमासीत्। इदं तु मम गुरूणां सकाशात् श्रुतम्, अतः मिथ्या न भवति। अस्तु, अयं मङ्गलश्लोकः, अस्य अर्थः किमर्थं वक्तव्यः, त्यजतु इत्युक्तं तैः। मङ्गलश्लोकः किल, ईशस्यैष निवेशितः पदयुगे भृङ्गायमाणं भ्रमच्चेतो मे रमयतु अविघ्नमनघ न्यायप्रसूनाञ्जलिः अस्तु। इह यं कमपि पुरुषार्थम् अर्थयमानाः इति आरभ्यते तदनन्तरं ग्रन्थः। तैः उक्तमस्ति, कारवोऽपि यं विश्वकर्मेत्युपासते सर्वं जातं जातिगोत्र प्रवरकुलचरणादिवत् आसंसारं प्रसिद्धानुभावे भगवति भवे सन्देह एव कुतः किं निरूपणीयं तथापि न्यायचर्चेयमीशस्य मननव्यपदेशभाग उपासना एव क्रियते श्रवणानन्तरागता इति सर्वं जातं। यदा हेतुभूति अकस्मात् इति आरब्धमस्ति, अरे अस्य अर्थः न ज्ञायते इति कृत्वा तदानीं विजयेन्द्राचार्याः इति आसन्। ते तेषामेव शिष्याः, परन्तु किञ्चिदिव अग्रेतनाः ते शिष्याः। तेषां भवान् पाठयतु इत्युक्तवन्तः। ते सात्विकाः, तर्हि गुरुणाम् आज्ञा इति कृत्वा ते पाठयितुम् आरब्धाः। परन्तु बहु कष्टं तैः अनुभूतं। तदानीं तावत् प्रकाशव्याख्यानं विना अन्यद्व्याख्यानं न लब्धमासीत्। भवद्भिरपि दृष्टं स्यात्, प्रकाशव्याख्यानमात्रसहितपुस्तकं किञ्चिदेकम् आसीत्। बोधन्यादिकम् अनन्तरमेव आगतं। बोधनी तु अद्भुतव्याख्यानं। बोधन्याम् एकं वाक्यमहं वदामि, घट्टकुट्यां प्रभातम् इत्यस्ति किल, तस्य विवरणं बोधन्याम् अस्ति। रात्रावेव शुल्कशाला अतिक्रमितव्येति गच्छतः तस्यामेव प्रभाता शर्वरी इति लिखितमस्ति तेन वरदराजेन, तार्किकरक्षाकारः सः। अतः तादृशग्रन्थः अयम्। एतैरपि पाठयितुं न शक्यते। किं अनन्तरं एते शिष्यास्तावत्, विद्यमानाः शिष्यास्तु अत्यन्तं प्रबुद्धाः। तैः प्रश्नाः क्रियन्ते तादृशसन्दर्भे। तदानीम् एते उत्तमूर्वीरराघवाचार्य महाशय स्वामिनः, ते तावत् तदानीं न्यायमीमांसा शिरोमणिः इति एक शिरोमणिः आसीत्। शास्त्रद्वयमपि एकशिरोमणौ अन्तर्भूतम्। एतैः तदर्थं मीमांसाशास्त्रम् अधीतम्। अधीत्य न्यायशास्त्रम् अधीयानाः एते अशृण्वन् इतः परं न्यायशास्त्रस्य पृथक् शिरोमणिः इति। परन्तु अधीतं तु अधीतमेव किल। अतः एव अत्र व्याख्याने भवद्भिः द्रष्टुं शक्यते, पार्थसारथिमिश्राणाम् अभिप्रायः तत्र तत्र तैः लिख्यन्ते। प्राभाकरमतं लिख्यते तत्र तत्र पक्षताविषये, पक्षत्व अप्रसिद्ध्या इति, पक्षत्व अप्रतीत्या इति एका पङ्क्तिरस्ति। तत्र पक्षताविषये तैः लिखितं। पक्षता तु कारणमेव नास्ति। इदं तु कुत्र अस्ति, तत्त्वचिन्तामणौ अन्ते पक्षताग्रन्थे अन्ते अस्ति, प्राभाकरः अस्तु इति अस्ति। एतत् सर्वम् आकलय्य तैः व्याख्यानं कृतं। तत्र व्याख्यानम् अति बाल्ये तैः 30तमे वयसि तैः प्रकाशितमस्ति। महता परिश्रमेण नाम तदानीं तावत् प्रकाशकः कोऽपि नास्ति, एतादृशक्लेशः। अस्तु, तथा तत्र आगतः अयं व्याख्याग्रन्थः। अस्मिन् व्याख्यानग्रन्थे अस्माभिः पुनः प्रकाशनीयमिति कृत्वा पुनः टङ्कितं। तत्र प्राचीनैः यत्र टङ्कणं कृतं तत्र अस्माभिः टङ्कणं न कर्तव्यं। क्रियते चेत् दोषाधिक्यम् अस्माभिः सम्पाद्येत। यतः तथा वयं न पश्यामः, तत्र तद्दृष्ट्या वयं न पश्यामः। अन्यस्य विधे
एवं भ्रमजनकं तत्र स्वयं वयं भ्रान्ताः अस्माभिः अन्येषां सविधे दत्वा करोतु इति उच्यते सः मदपेक्षया अपि भ्रान्ततरः भवति एतादृशरीतिः अनिवार्या वर्तते इदानीन्तनकाले अस्तु एतत् सर्वं किमर्थमहं वदामि इत्युक्तौ न्यायकुसुमाञ्जलिग्रन्थस्य एतावत् पृष्ठभूमिः अस्ति अत्र तमिळ्नाडु प्रदेशे अस्य ग्रन्थस्य कश्चन उद्भवः पुनरुद्भवः जातः दैवात् अस्माकं पाठ्यक्रमे मया उक्तं किल आसीत् अस्माकं गुरुच इदं तु स्वकीयविषयः उच्यते अस्माकं गुरुचरणैः आरब्धः न्यायकुसुमाञ्जलिः पाठार्थं मम तु अवगतिरेव न जाता अन्यत् सर्वम् अवगतं वा इति न प्रष्टव्यं तदवगतं नावगतं मया उक्तम् इदं मास्तु तर्हि व्युत्पत्तिवादं पठामि व्युत्पत्तिवादम् अपाठयन् व्युत्पत्तिवादस्तु समाप्तः तदनन्तरं कुसुमाञ्जलिः इति तैः पुनः उक्तं मया उक्तं मास्तु अयं कठिनः ग्रन्थः वर्तते इति तदानीं तैरुक्तं कठिनश्चेत् किं कुर्मः परीक्षायां तु अस्ति किल इति वस्तुतः मया किं कृतम् इदं न्यायभाष्य अध्यायद्वयम् अत्र तु स्तपकद्वयम् इति मन्ये स्तपकद्वयं वा सार्धस्तपक तत्र व्याप्यत्वा सिद्धो अन्तर्भावः इति अस्ति अप्रयोजकोऽपि अत्र प्रथमो भागः तावत्पर्यन्तं कण्ठस्थीकृतम् अर्थः न ज्ञातः बाल्यमस्ति कण्ठस्थीकृतं सहस्रनामस्तोत्रं कण्ठस्थीकृत्य कन्नडे इदानीं सर्वं विस्मृतं कदा शब्द एव कण्ठस्थीकृतः किल शब्द एव कण्ठस्थीकृतः परन्तु अत्र श्रीधर उपाध्याय महाभागेन उक्तमिति उक्तम् अनन्तरं प्राचार्यैः अन्यैः सर्वैरपि उक्तं प्राधान्येन वासुदेवस्य अपि प्रेरणा अस्ति सः अन्यथा चिन्तयति भयमपि अस्ति तस्य अतः किं कृतवान् अङ्गीकृतवान् मुख्यं कारणमिति अस्ति न्यायकुसुमाञ्जलिग्रन्थः एकवारं श्रोतव्यः इति मम बाल्यकाले मया यथा पठितं तस्मिन् समये मम तथा प्रबुद्धता नासीत् तथा प्रबुद्धता इदानीमपि नास्ति इदानीं तदपेक्षया किञ्चित् अधिकमस्ति किञ्चित् परिश्रमः ग्रन्थपरिश्रमः यत् सर्वम् अस्ति व्युत्पत्तिरस्ति अतः तस्मिन् काले पठितं तथैव तिष्ठति कोऽपि पठितं नागच्छति मम सविधे अहमपि न पाठितवान् अयम् अस्माकं महेश्वरन् किञ्चित् दूरं पठितवान् अतः अत्र लेखनेन ज्ञातं तत्र किमपि लिखित्वा स्थापितवान् तस्यैव इदं पुस्तकम् अस्ति मध्ये एव त्यक्तमस्ति अनेन ज्ञायते तावद्दूरमेव तेनापि पठितमिति अतः अयम् एकः सन्दर्भः लब्धः न्यायकुसुमाञ्जलि ग्रन्थं श्रोतुं बलिरामशुक्लमहाभागाः इति केचन आसन् तैः सर्वदा उच्यते आस्तिकाश्चेत् के चेत् आस्तिकाश्चेत् नैयायिकाः एव आस्तिकाः ते एव ईश्वरास्तित्वं समर्थितवन्तः इति तथा किमपि नास्ति तेषां श्रद्धाविशेषः शास्त्रं नाम वेदान्तः तथापि आस्थाविशेषम् अहम् अत्र अनुवदामि तावदेव ईश्वरकारिणः तत्र इदमपि वदामि अहम् अस्माकं तु भाष्ये शास्त्रयोनित्वाधिकरणे महता ग्रन्थेन ईश्वरानुमानं खण्डितं तदपेक्षया अधिकतया न्यायसिद्धान्तग्रन्थे ईश्वरानुमानखण्डनं वर्तते व्यतिरेकव्याप्तौ अत्र असिद्धिं प्रदर्श्य खण्डितवन्तः अत्र विशेषविरोधादिकम् अस्ति किल तत्सर्वं ते समर्थितवन्तः टीकायां यदस्ति तत्सर्वं समर्थितवन्तः एतत् सर्वं भवति चेदपि कुसुमाञ्जलिग्रन्थः तिष्ठत्येव कुसुमाञ्जलिग्रन्थः तिष्ठत्येव तस्य महत्ता वर्तते अत्र वेदान्तीनाम् एवं स्वभावः वर्तते तेषां प्रतिपक्षग्रन्थाः ये न्यायग्रन्थाः भवन्ति मीमांसाग्रन्थाः भवन्ति तान् ग्रन्थान् यावानर्थ उदपाने इति न्यायेन ते स्वीकुर्वन्त्येव यत्र भाट्टमीमांसायां तत्र ते अस्माकं शास्त्रिणः सन्ति तत्र अद्वैतखण्डनमेव वर्तते शास्त्रदीपिकायां यावद् अद्वैतखण्डनम् अस्ति अन्यत्र नास्ति तथापि यावानर्थ उदपाने इति न्यायः अस्ति यावान् अंशः स्वीकर्तव्यः तथैव न्यायकुसुमाञ्जलिग्रन्थे उपादेय अस्माकं विशिष्टाद्वैतनापि उपादेय अंशाः बहवः सन्ति अनियम्यस्य नायुक्तिः नानियन्तोपपादकः नवानयोर्विरोधोऽस्ति प्रसिद्धे वाप्यसौ समः मयापि वाक्यार्थः उक्तः तत्र अयं श्लोकः
अयं श्लोकः वेदान्तदेशिकी तत्त्वमुक्ता कल सर्वार्थसिद्धौ उदाहृतः। तैः तेषां तत्र वंशे आचार्याः आसन्, प्रवतार्तिवरदाचार्यः इति मातृवंशे। तेषां वेदान्त उदयनः इति संज्ञैव आसीत्, परन्तु उदयनाचार्याः ते तु वैष्णवः न, ते तु साक्षात् ते श्रीवैष्णवः न, तावन्मात्रं वदामि, ते श्रीवैष्णवः न, ते तु शैवाः विश्वासैकभुवं शिवं प्रति नमन् भूयासम् अन्त्येष्वपि इति कारमिति श्लोकः वर्तते। तथापि एतत् सर्वं तु प्राचीनकाले ते नापश्यन्, तेषां विद्यैकप्राधान्यं विद्यैकदृष्टिः आसीत्। कुसुमाञ्जलिकाराः उदयनाचार्य अत्यन्तं प्रमाणभूताः। इदानीम् अहं पठन् अस्मि न्यायपरिशुद्धिः इति एकः ग्रन्थः, वेदान्तदेशिकानां ग्रन्थः। तस्मिन् ग्रन्थे निग्रहस्थानस्य विषये, जातिविषये महान् विचारः वर्तते। सर्वत्रापि न्यायपरिशिष्टं, तात्पर्यपरिशुद्धिः इत्यादि ग्रन्थान् आश्रित्य विवरणं कृतमस्ति। अतः उदयनाचार्यः अस्माकं बहु अत्यन्तं पूज्याः सर्वे, न केवलं तत् वेपतूरु सुब्रह्मण्यशास्त्रिणः पण्डितराजाः, तैः तन्त्रार्थप्रसूनमञ्जरी मालिका सा तस्मिन् ग्रन्थे उदयनाचार्याणां ग्रन्थमाश्रित्य विवरणं कृतमस्ति। परन्तु उदयनाचार्याणां तु अन्तिमं विषयम् एकं वदामः, इदानीं स्मृतः विषयः कश्चन उच्यते। उदयनाचार्याणां निर्णयाः ये भवन्ति, एते निर्णयाः आधुनिकतर्के कदाचित् न स्वीकृताः स्युः। आकांक्षा, जिज्ञासां प्रति योग्यता, श्रोतरि तदुत्पाद्य संसर्ग अवगम प्रागभावः, स्मारित तदाक्षिप्तयोर अविनाभावे सति लिखन्ति। नवीनग्रन्थे कुत्रापि अस्ति वा? नास्ति। अत्र न स्वीक्रियते चेदपि अत्र ईश्वरानुमानम्, अत्र अनुपलब्ध्यादिखण्डनं तावत् अस्माकम् अत्यन्तम् उपादेयमस्ति। अनुपलब्ध्य तत्र मीमांसकाः स्वीकुर्वन्ति न स्वीकुर्वन्ति अन्यदेव तत् स ग्रन्थः पठनीयः किल, तत्र तटस्थरीत्या किल ग्रन्थः पठनीयः। अहं न श्वसामि इत्युक्तौ न भवति किल। तत्र अर्थापत्तिखण्डनम्, उपमानं तु मीमांसकोक्त उपमानम् अन्यत्, नैयायिकोक्त उपमानम् अन्यत्। एतत् सर्वं तु पठनीयं। ह्यः केनचित् उक्तं किल, भवता उक्तं व्याप्यत्वा सिद्धि, तत्र महान् विचारः वर्तते। अतः एतत् सर्वम् एतैः सर्वैरपि सङ्कलय्य अत्र उक्तमस्ति। मम पक्षतः मम अज्ञानं तदा प्रकटीकृतं। तत् कारणमिति चेत् मम अभ्यासः अस्मिन् ग्रन्थे न्यूनः, अतः अहं तदर्थम् अध्यक्षाणां सविधे क्षमां प्रार्थये। तत्र कदाचित् मम अज्ञानप्रकटनमपि तत्र आसीत्। एतावदहम् उक्त्वा विरमामि, अधिकसमयः स्वीकृतः। अत्र प्रांशुपालमहाभागानाम्, उपाध्यायमहाभागानाम्, अन्येषां सर्वेषामपि मम धन्यवादाः। एतावता दिनद्वये अस्माभिः अनुष्ठिता इयं वाक्यार्थविचारगोष्ठी समाप्तिं प्राप्नोति। इदानीं संक्षेपेण धन्यवादः अस्माभिः समर्पणीयः अस्ति। कालस्तु अतीतः इति कृत्वा अत्यन्तं संक्षेपेण क्रियाङ्गत्वेन इदं धन्यवादभाषणं क्रियते। अत्र अस्माकं आमन्त्रणम् अङ्गीकृत्य समागताः सर्वेपि ज्येष्ठाः, वरिष्ठाः, विद्वांसः, अध्यक्षपादाः, ते सश्रद्धं वाक्यार्थान् श्रुतवन्तः इति तेभ्यः सर्वेभ्योऽपि धन्यवादान् समर्पयामः। वस्तुगत्या एतादृशी न्याय गोष्ठी एका अस्माकं संस्थायां प्रतिवर्षमिव कर्तव्यत्वेन वर्तते, तत्र व्यवस्था वर्तते। तथा च इदं चिन्तयामः, यथा अन्यत्र नव्यन्यायशास्त्रे विचाराः प्रवर्तन्ते, एवमेव प्रतिवर्षम् अत्र तु एतादृशे सन्दर्भे प्राचीनन्यायग्रन्थं कञ्चन आदाय, आचार्यादीनां निर्देशमनुसृत्य कञ्चन ग्रन्थम् आदाय विचारान् कुर्मः। प्रतिवर्षं कर्तव्यमस्ति। अस्मिन् वर्षे यथा भवन्तः सर्वे सहयोगं कृतवन्तः, तथा प्रतिवर्षमपि अस्माकम् आह्वानम् अङ्गीकृत्य एवमेव समागत्य अनुग्रहः कर्तव्यः इति प्रार्थयामश्च। सर्वेषां
सुहृदाम् अस्माकं सुहृदः ये वाक्यार्थं विहितवन्तः तेभ्योऽपि एवं धन्यवादाः वितीर्यन्ते। पूर्वोक्तां प्रार्थनामपि निवेदयामः। एवं अस्य कार्यक्रमस्य वस्तुगत्या धनराशिं प्रदाय अस्य वस्तुतः निर्वाहकाः भवन्ति रामनाथन् जस्टिस् रामनाथन् महोदयाः। तेभ्यः हार्दं कार्तज्ञं वितरामः। महामहोपाध्यायाः कृष्णमूर्तिशास्त्रिवर्याः तत् अनुग्रहं कर्तुं स्वमेधया एव आगतवन्तः सन्ति। तेभ्यः धन्यवादान् वितरामः। विशिष्य अस्माकं कुलपति महोदयाः प्रातः सश्रद्धम् अत्र कार्यक्रमं वीक्षितुम् अन्तर्जालमाध्यमेन समागत्य किञ्चित् शास्त्रार्थं च कृतवन्तः प्रातः। तेभ्यः धन्यवादान् वितरामः। एवं अन्ये अत्र अस्माकं यद्यपि कार्तज्ञं न वक्तव्यम्, अस्मदीयाः एव सर्वेपि अध्यापकाः वर्तन्ते। अस्य पृष्ठतः प्रवर्तकाः ये भवन्ति, अस्माकं प्रेरकाः प्राचार्यवर्याः वर्तन्ते, सेक्रेटरी महोदयाः वर्तन्ते। एवं अस्य कार्यक्रमस्य समायोजनाय अनेकविधं प्रयत्नं कृतवन्तः। डिजिटल् कैम्पस् पक्षतः हरिहरन् महोदयाः तत् सम्बन्धिनः अन्येपि वर्तन्ते। अस्माकम् आचार्याः वर्तन्ते। अनन्तरं अन्ये च अतिरिक्ताः ऑफिस् मध्ये कार्यदर्शिनः वर्तन्ते, पाचकाः एवं कर्मकराः, छात्राः, परिवेशकाः, चित्रग्राहकाः एवं रीत्या ये प्रत्यक्षतया परोक्षतया वा उपकारं कृतवन्तः तेभ्यः सर्वेभ्यः धन्यवादान्। विशिष्य रघुमहोदयाः उमापतिमहोदयाश्च पाकस्य निर्वाहाय विशिष्य प्रयत्नं कृतवन्तः सन्ति। ते अग्रेपि कार्यक्रमाः अनुवर्तन्ते, ते तत्र निर्वाहकत्वेन भवन्ति। राजन् महोदयाः सेक्रेटरी अस्माकं चेर्मेन् स्थाने वर्तन्ते। तेपि सहर्षम् इदम् आह्वानम् अङ्गीकृत्य समागताः। स्वात्मने च धन्यवादः। एवं सर्वेभ्योऽपि सर्वशब्देन परिगृहीतुं अशक्याः केऽपि न सन्ति इति ईश्वरं भगवन्तमेव साक्षिणं कृत्वा सर्वेभ्यः धन्यवादान् वितीर्य वाचमुपसंहरामि। शान्तिपाठः। सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्ति।